ॐ श्रीपरमात्मने नमः दामोदराष्टकमु नमामीश्वरं सच्चिदानन्दरूपम् लसत्कुण्डलं गोकुले भ्राजमानं यशोदाभियो लोखलाधावमानं परामृष्टमत्यन्ततो गोप्या। रुदन्तं मुहुर्नेत्रयुग्मं रुजन्तं कराम्भोजयुग्मेन सातङ्कनेत्रं मुहुश्वासकम्पत्रिरेखाङ्कण्ठ स्थितग्रैव दामोदरं भक्तिबद्धम् इति दृक्स्वलीलाभिरानन्दकुण्डे स्वघोषं निमज्जन्तमाख्यापयन्तम् तदीयेषिताग्नेषु भक्तैर्जितत्वं पुनः प्रेमतस्तं शितावृत्तिवन्दे वरं देवमोक्षं न मोक्षावधिं वा न चाण्यं वृणेहं वरेशादपिह इदन्ते वपुर्नाथ गोपालबालं सदा मे मनस्य विरास्तां किमन्यैः इदन्ते मुखाम्भोजमत्यन्तनीलैर्हृतं कुन्तलैः स्निग्धरक्तैश्च गोप्या मुहुश्चुम्बितं बिम्बरक्तधरं मे मनस्याविरास्ताम् अलं लक्षलाभैः नमो देव दामोदरानन्दविष्णो प्रसीदप्रभो दुःखजालाब्धिमग्नम् कृपा वृष्ट्याति वता नो गृहाणे श माम् अग्नमेध्यक्षि दृश्यः कुबेरात्मजौ बद्धमूर्त्यैव यद्वत् त्वया मोचितौ भक्तिभाजौ कृतौ च तथा प्रेमभक्तिं स्वकं मे प्रयच्छ न मोक्षे ग्रहो मेऽस्ति दामोदरेह नमस्ते स्तु दाम्ने स्फुरद्दीप्तिधाम्ने त्वदीयोदरायाथ विश्वस्य धाम्ने नमो राधिकायै त्वदीयप्रियायै नन्तलीलाय देवाय तुभ्यम् इति श्रीमत्पद्मपुराणे श्रीदामोदराष्टकं सम्पूर्णम् हरिः ओं श्रीगुरुभ्यो नमः श्रीकृष्णशरणं मम